इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी असमस्य गुवाहाटी नगरे 11,000 कोटितोप्यधिक रूप्यकाणाम् अनेक विकास परियोजनानां लोकार्पणं शिलान्यासं च कृतवान्। प्रधानमन्त्री उक्तवान् यत् अद्य लोकार्पिताः परियोजनाः पूर्वोत्तरक्षेत्रस्य अन्यैः दक्षिण एशिया देशैः सह सम्पर्कं सुदृढं करिष्यन्ति, उद्योगस्य अवसरान् च वर्धयिष्यन्ति। नगरीय ग्रामीण क्षेत्रयोः मध्ये अन्तरं पूरयितुं भारतीय जनता पार्टी दलेन गांव चलो अभियानं प्रारब्धम्। चिली देशस्य मध्यभागे बहु जनसंख्यायुतं भागं निकषा वन्याग्निना न्यूनातिन्यूनम् 51 जनाः दिवंगताः अभवन्। अपि च विशाखापत्तनम नगरे द्वितीय क्रिकेट चषक क्रीडायाः तृतीये दिने द्वितीय पर्याये भारतेन इंग्लैंड विरुद्धम् उत्तमा अग्रता प्राप्ता। अथ वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेन्द्र मोदी असमस्य गुवाहाटी नगरे 11,000 कोटितोपि अधिक रूप्यकाणाम् अनेक विकास परियोजनानां लोकार्पणं शिलान्यासं च कृतवान्। सः उक्तवान् यत् अद्य लोकार्पिताः परियोजनाः पूर्वोत्तरक्षेत्रस्य अन्यैः दक्षिण एशिया देशैः सह सम्पर्कं सुदृढं करिष्यन्ति, उद्योगस्य अवसरान् च वर्धयिष्यन्ति। सः अवदत् यत् एताः परियोजनाः पर्यटनक्षेत्रे उद्योगस्य अवसरान् वर्धयिष्यन्ति। श्री मोदी उक्तवान् यत् असमस्य 7,000 युवानः स्वशस्त्राणि त्यक्त्वा देशस्य प्रगतेः कृते कार्यं कर्तुं प्रतिज्ञां कृतवन्तः। सः अवदत् यत् बहुषु क्षेत्रेषु सशस्त्र सेना विशेष शक्तिविधिम् इत्याख्यं निष्कासितं वर्तते। प्रधानमन्त्रिणा उक्तं यत् असम देशे भाजपा सर्वकार आगमनात् पूर्वं केवलं 6 चिकित्सा महाविद्यालयाः आसन्, परम् अधुना 12 चिकित्सा महाविद्यालयाः सन्ति। सः अवदत् अद्य असम राज्यं पूर्वोत्तरे कर्करोग चिकित्सायाः प्रमुखं केन्द्रं वर्तते। मोदी उक्तवान् देशे तीर्थयात्राः, मन्दिराणि, आस्थास्थानानि च केवलं भ्रमणस्थानानि न सन्ति, अपितु एतानि भारतस्य सभ्यतायाः सहस्राधिक वर्षाणां यात्रायाः स्थिरचिह्नानि सन्ति। प्रधानमन्त्रिणा उक्तं यत् स्वातन्त्र्यानन्तरं ये नेतारः बहुवर्षाणि यावत् सत्तायाम् आसन्, ते पवित्र पूजास्थानानां महत्त्वम् अवगन्तुं न शक्तवन्तः। सः अवदत् कोऽपि देशः स्वस्य इतिहासस्य उपेक्षां कृत्वा प्रगतिं कर्तुं न शक्नोति, किन्तु विगत 10 वर्षेषु देशस्य स्थितिः परिवर्तिता वर्तते। नगरीय ग्रामीण क्षेत्रयोः अन्तरं पूरयितुं भाजपा दलेन गांव चलो अभियानं प्रारब्धम्। अस्मिन् अभियाने दलकार्यकर्तारः 7 लाख ग्रामेषु गमिष्यन्ति। सर्वेषु नगर केन्द्रेषु प्रधानमन्त्रिणा नरेन्द्र मोदी द्वारा कृत कार्यस्य सूचना अन्तिम व्यक्तिपर्यन्तं प्रसारिता भविष्यति। अस्मिन् अभियाने 30 लक्षाधिकाः कार्यकर्तारः भागं गृह्णन्ति। भाजपा दलस्य अध्यक्षः जेपी नड्डा ह्यः हिमाचल प्रदेशस्य भवरणातः गांव चलो अभियान इत्यस्य अभियानस्य शुभारम्भं कृतवान्। सः ग्रामजनैः सह ग्रामस्तरीय समागमं कृतवान्। स्वसहाय समूहस्य महिलाभिः सह अपि संवादं कृतवान्। कृषक समूहस्य नेतृत्वे राष्ट्रिय स्तरस्य कार्यक्रमः प्रचलति। ग्रामजनैः निर्मितेषु आदर्श स्थानीय उत्पादनेषु अपि नड्डा महोदयः तीव्र रुचिं दर्शितवान्। सः जनेभ्यः गांव चलो अभियानस्य विषये अपि अवगमनं कारितवान्। अस्मिन् अवसरे केन्द्रीय मन्त्री अनुराग सिंह ठाकुरेण सह अन्येपि वरिष्ठ दलनेतारः उपस्थिताः आसन्। अद्य उत्तरप्रदेशे अपि भाजपा दलेन गांव चलो अभियानस्य आरम्भः कृतः। दलेन फेब्रुवरी मासस्य 11 दिनाङ्कपर्यन्तं राज्ये एतत् अभियानं चालयिष्यते। मुख्यमन्त्री योगी आदित्यनाथः, प्रदेशस्य दलाध्यक्षः भूपेन्द्र सिंह चौधरी, राज्य सर्वकारस्य मन्त्रिणः, सांसदाः, विधायकाः, वरिष्ठनेतारः, कार्यकर्तारः अभियानस्य अस्य अवधौ ग्रामेषु वासं कृत्वा प्रधानमन्त्रिणः नरेन्द्र मोदिनः नायकत्वे केन्द्र सर्वकारस्य जनकल्याण योजनानां विषये जनान् जागरूकान् करिष्यन्ति। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूस् ऑन
AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। चिली देशस्य मध्यभागे बहुजनसंख्यायुतं भागं निकषा वन्याग्निना प्रायः 51 जनाः दिवङ्गताः अभवन्। आधिकारिकसूचनानुसारं मृतकानां संख्यानां संवर्धनं भवितुं शक्यते, यतोहि आपत्कालीनसेवाः नगरीयक्षेत्रेषु अग्निप्रज्वालनस्य शमनाय संघर्षरताः सन्ति। आपत्कालिकस्थितेः कारणात् देशस्य मध्यदक्षिणीयक्षेत्रेषु आपत्कालिकस्थितिः घोषिता। एकस्मिन् दूरदर्शनसंवादे राष्ट्रपतिः गैब्रियल बोरिकः अवदत् यत् स्थितिः गभीरा अस्ति, यतोहि वालपराइसो इत्यस्मिन् क्षेत्रे 4 स्थानेषु अग्निघटनाः समुत्पन्नाः अभवन्, यत्र हि 10,00,000-अधिकजनाः निवसन्ति। अग्निशमनार्थम् उदग्रविमानानि, ट्रक् वाहनानि तत्र कार्यरतानि सन्ति। गृहमन्त्री श्री अमित शाहः अद्य नवदिल्ल्यां महान्यायवादिनां, महान्यायाभिकर्तॄणां च सम्मेलनसमारोहस्य समापनसत्रं सम्बोधितवान्। ह्यः प्रधानमन्त्रिणा कार्यक्रमस्य अस्य उद्घाटनं कृतमासीत्। उद्घाटनसत्रं सम्बोधयता प्रधानमन्त्रिणा उक्तं यत् 21 शताब्दस्य समाह्वानानां समाधानं 20 शताब्दस्य रूपरेखानुसारं नैव भवितुं शक्यते। श्रीमोदिना सबलम् उक्तमासीत् यत् पुनर्विचारस्य, पुनः कल्पनायाः, पुनः प्रारूपस्य च सम्प्रति आवश्यकता विद्यते। सम्मेलनस्य अस्य विषयो वर्तते यत् न्यायप्रदाने बाह्यसीम्नः समाह्वानानि इति। न्यायमूर्तिः ऋतुबाहरी उत्तराखण्डस्य उच्चन्यायालयस्य प्रथममहिला मुख्यन्यायाधीशरूपेण शपथं गृहीतवती। राज्यपालः सेवानिवृत्त लेफ्टिनेंट जनरल गुरमीत सिंहः तस्यै शपथग्रहणं कारितवान्। न्यायाधीशः ऋतुबाहरी उत्तराखण्ड उच्चन्यायालयस्य प्रथमा महिला मुख्यन्यायाधीशः अभवत्। अस्मात् पूर्वम् एषा पंजाब हरियाणा उच्चन्यायालयस्य वरिष्ठ न्यायाधीशत्वेन कार्यं कृतवती अस्ति। नवदिल्ल्याम् अस्य वर्षस्य मार्च मासस्य 31 दिनाङ्कं यावत् आयुष्मान भारत प्रधानमन्त्री जन आरोग्य योजनायाः क्रियान्वयनाय अखिल भारतीय आयुर्विज्ञान संस्थानं सर्वेषु मण्डलेषु केन्द्रेष्वपि आयुष्मान सुविधा केन्द्राणि स्थापयिष्यति। एम्स इत्याख्यस्य संस्थानस्य निदेशकः डॉक्टर एम श्रीनिवासः प्रावोचत् यत् एतत् आयुष्मान सुविधा केन्द्रम् अस्याः योजनायाः अन्तर्गतमेव इतोप्यधिकं सेवाः सुदृढीकर्तुं सुलभतया प्राप्तुं च एकः महत्वपूर्णः पदक्षेपो भविष्यति। तेनोक्तं यत् एतानि केन्द्राणि नियोजितरूपेण सुलभतया प्राप्तेषु स्थानेषु स्थापयिष्यन्ते। यत् योजनायाः अन्तर्गतं लाभप्राप्तेभ्यः रोगिभ्यः परिचारकेभ्यः च केन्द्रीकृत केन्द्ररूपेण कार्यं समाचरिष्यन्ति। एतानि केन्द्राणि आसप्ताहं 24 होरां यावत् कार्यं विधास्यन्ति। लोकसभाध्यक्षेण ओम बिर्ला इत्यनेन अद्य नवदिल्ल्यां संविधान सदनस्य केन्द्रीय कक्षे पूर्व लोकसभा अध्यक्षाय एम अनन्तशयनम अयंगार इत्यस्मै तस्य जन्मजयन्त्यवसरे पुष्पाञ्जलिः समर्पिता। अयंगार वर्यः एकः अनुभवी स्वतन्त्रता सेनानी, प्रख्यात सांसदः च आसीत्। राज्यसभायाः उपसभापतिना हरिवंशेन, संसत्सदस्यैः, अन्यैः अधिकारिभिश्च तस्मै पुष्पाञ्जलिः समर्पिता। विशाखपत्तनम नगरे द्वितीय क्रिकेट निकष क्रीडायाः तृतीये दिने द्वितीय पर्याये भारतेन इंग्लैंड विरुद्धम् उत्तमा अग्रता प्राप्ता। भारतेन इंग्लैंड दलाय 19-300 धावनाङ्कानां लक्ष्यं दत्तम्। इंग्लैंड दलम् एकक्रीडकहानौ 67 धावनाङ्कादग्रे श्वः खेलिष्यति। भारतस्य शुभमन गिल 4+100 धावनाङ्कान् अर्जितवान्। एतत् तस्य क्रिकेट चषक क्रीडायां तृतीयं शतकं वर्तते। अस्मात् पूर्वम् इंग्लैंड दलेन प्रथमपर्याये केवलं 53+200 धावनाङ्काः अर्जिताः आसन्। जशप्रीत बुमराहः 6 स्तोभान् प्राप्य 50+100 स्तोभानाम् आकाङ्क्षां पारितवान्। सः भारतस्य प्रथमः गेन्दकः अस्ति यः एतत् कृतवान्। पञ्चक्रीडायाः क्रिकेट चषक क्रीडा शृङ्खलायां प्रथमचषक क्रीडायां विजयं प्राप्य इंग्लैंड दलम् 1-0 इत्यन्तरालेन अग्रे अस्ति इति वार्ताः।